गङ्गातरङ्गरमणीय जटाकलापौ गौरी निरन्तर विभूषित वामभागम् नारायण प्रियमनङ्गमदापहारौ वाराणसीपुरपतिम् भज विश्वनाथम् वाचामगोचरमनेकगुणस्वरूपौ वागीश विष्णुसुरसेवितपादपीठम् वामेन विग्रहवरेण कळत्रवन्तौ वाराणसीपुरपतिम् भज विश्वनाथम् भूताधिपम् भुजगभूषणभूषिताङ्गम् व्याघ्राजिनाम्बरधरम् जटिलम् त्रिनेत्रम् पाशाङ्कुशाभयवरप्रदशूलपाणिम् वाराणसीपुरपतिम् भज विश्वनाथम् सीतांशुशोभितकिरीटविराजमानम् फालेक्षणानलविशोषितपञ्चबाणम् नागाधिपारचितभासुरकर्णपूरम् वाराणसीपुरपतिम् भज विश्वनाथम् पञ्चाननम् दुरितमत्तमतङ्गजाना नागान्तकम् दनुजपुङ्गवपन्नगानाम् दावानलम् मरणशोकजराटवीनाम् वाराणसीपुरपतिम् भज विश्वनाथम् तेजोमयम् सगुणनिर्गुणमद्वितीयम् आनन्दकन्दमपि राजितमप्रमेयम् नागात्मकम् सकलनिष्कळमात्मरूपम् वाराणसीपुरपतिम् भज विश्वनाथम् आशाम् विहाय परिहृत्य परस्य निन्दाम् उपेरतिम् च सुनिवार्य मनः समाधौ आदाय हृत्कमलमध्यगतम् प्रदेशम् वाराणसीपुरपतिम् भज विश्वनाथम् रागादिदोषरहितस्वजनानुरागम् वैराग्यशान्तिनिलयम् गिरिजासहायम् माधुर्यधैर्यशुभगम् गरलाभिरामम् वाराणसीपुरपतिम् भज विश्वनाथम् वाराणसीपुरपतेस्तवनम् शिवस्य व्यासोक्तमष्टकमिदम् पठिता मनुष्याः विद्याम् श्रियं विपुलसौख्यमनौतकीर्तिम् सम्प्राप्य देहविलये लभते च मोक्षम् विश्वनाथाष्टकमिदम् यः पठेच्छिव सन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते।